सिद्धाय नमः, सिद्धसरस्वत्यै नमः, क्षमायै नमः, कान्त्यै नमः, प्रभायै नमः, ज्योत्स्नायै नमः, पार्वत्यै नमः, सर्वमङ्गलाय नमः, शैलुराय नमः, ब्रह्माय नमः, नीलाय नमः, पीताय नमः, रामाय नमः, कृष्णाय नमः, पीताय नमः, कपूराय नमः, प्रदान्यै नमः, विन्ध्यवासिन्यै नमः, कर्मलोचनाय नमः, प्रधानिन्यै नमः, महामात्रे नमः, जगन्मात्रे नमः, दुर्गायै नमः, दुर्गाविनाशिन्यै नमः, दुर्गाविनाशिन्यै नमः, वरामुखे नमः, सुभद्रायै नमः, ज्योत्यै नमः, कुमुदवासिन्यै नमः, दुर्गायै नमः, दुर्लभायै नमः, विद्यायै नमः, दुर्गत्यै नमः, क्षीरार्णवसुधायै नमः, बालायै नमः, बालिकायै नमः, सिंहवाहिन्यै नमः, ओंकारायै नमः, सदाकारायै नमः, क्रियापत्यै नमः, सद्भूत्यै नमः, तारिण्यै नमः, श्रद्धायै नमः, सद्गत्यै नमः, सत्परायणायै नमः, सिद्धवे नमः, सिद्धार्थिन्यै नमः, यतीन्द्रायै नमः, शारदायै नमः, हंसवाहनायै नमः, कुण्डासनायै नमः, जगद्धात्र्यै नमः, सहस्राक्षे नमः, सहस्रपदे नमः, सुश्रोण्ये नमः, भगमालिने नमः, कौशिक्यै नमः, गङ्गत्यै नमः, शिवायै नमः, शर्मणायै नमः, करुणाशिन्यै नमः, शर्मणवत्यै नमः, सीतायै नमः, श्यामायै नमः, कृष्णायै नमः, पीतायै नमः, कर्पूरायै नमः, विधायै नमः, सृष्टायै नमः, जरायै नमः, ब्रह्मायै नमः, भुजङ्गाकारशायिन्यै नमः, योगदशसप्तकल्पायै नमः, नाभिनागप्रणालिन्यै नमः, वल्लितन्तसमुत्थानाय नमः, जगद्व्यापिने नमः, षड्रसा स्वादुरूपाय नमः, श्वासोच्छ्वासगतये नमः, रत्नपुष्ट्यै नमः, जलोदकाय नमः, औषध्यै नमः, वैद्यमात्रे नमः, द्रव्यशक्त्यै नमः, प्रभावन्यै नमः, वैद्यविद्याय नमः, चित्ताय नमः, उपध्याय नमः, रोगनाशिने नमः, बाणाय नमः, हृदयाय नमः, सर्वमात्राय नमः, जगत्याय नमः, सर्वरुद्राय नमः, वाग्वाय नमः, मन्दरूपाय नमः, मन्दरूपाय नमः, लोकदाय नमः, अन्त्यन्ये नमः, अन्त्यसुधाकाराय नमः, काराबन्धविमोचने नमः, शृङ्खलाय नमः, कलहाय नमः, विद्याय नमः, प्रबन्धविमोचने अमोक्षण्ये नमः, अम्बिकाय नमः, अम्बालिकाय नमः, अम्बायै नमः, स्वस्ताय नमः, साधुजनार्जिताय नमः, कौलिक्ये नमः, कुलविद्याय नमः, कुकुराय नमः, कुलपूजिताय नमः।